सर्वेभ्यः नमो नमः, सुप्रभातं च। अथ भारतीये नाट्यशास्त्रे तालवाद्यविधिः नाम 31तम अध्यायस्य चतुर्थभागं शृणुमः। अतः परं प्रवक्ष्यामि गीतानां वस्तुकल्पनं कला षोडश विज्ञेया मात्रा सर्वेषु वस्तुषु तस्याश्चैव चतुर्भागः पादभागः प्रकीर्तितः। आदौ गुर्वष्टकं कृत्वा न्यसेल्लघ्वष्टकं तथा तत्रोपवहनं कार्यं प्रथमे तु गुरुद्वये गुर्वक्षरे तृतीये तु तदस्यात् प्रत्युपोहनं गुर्वक्षरे चतुर्थे तु शम्याकार्या च पंचमे षष्ठसप्तमयोस्तालः शम्या गुर्वक्षरेष्टमे तदोर्थकलिकान् पादान् कुर्यात् लघ्वक्षरेषु तु गुर्वक्षरे तालगते पादास्तु कलिकामताः शम्या तालौ तालशम्य तेषु कुर्यात् क्रमेण तु तालां शम्यां च तालां च सन्निपातं तथैव च। एवमेककलो ज्ञेयस्तालयोगस्तु मद्रके गुरुविश्लेषणादेतद्विकलं परिकीर्तितं विश्लेषणे कलाश्चात्र पूर्वं निवेशयेत्। द्विकले मद्रके चैव त्रिकलं स्यादुपोहनं कलिकं द्विकलं वापि भवेत् च प्रत्युपोहनं द्विर्भावाद्विकलस्यैव विज्ञेयं तु चतुष्कलं सप्तमे लघुनित्वन्ते दुर्भावोऽस्मिन् विधीयते। चतुष्कले त्रविहितं कलाष्टकमुपोहनम् एका द्वे वा चतस्रो वा तथा स्यात् प्रत्युपोहनं यथाक्षरस्य कर्तव्यं मद्रकस्य तु शीर्षकं यथाक्षरः पञ्चपाणिर्द्विकले द्विकलः स्मृतः चतुष्कलस्तु कर्तव्यो मद्रके तु चतुष्कले त्रिवस्तु त्रिप्रमाणश्च त्र्यशतालसमुद्भवम् इत्युक्तं मद्रकं पादैस्त्रयोदशभिरन्वितं गुर्वक्षराणि चत्वार्यथ लघून्यथा तृतीये च चतुर्थे च शम्या तालौ लघुष्वपि तालं शम्यां च तालं च सन्निपातं च योजयेत्। लघ्वक्षरैः सकलिकैः पादैः सम्यक् प्रयोजयेत् यथाक्षरं बुधैरेतत् विज्ञेयम् अपरान्तकम्। आदौ कलोपवहनं विश्लेषाद्विगुणं भवेत् द्विकले कलिकं ज्ञेयं द्विकलं चाप्युपोहनं कलिकं कलिकं चेष्टं तथैव प्रत्युपोहनम्। उपोहनं प्रत्युपोहनं निष्क्रामं प्रवेशं निष्क्रामं शम्य निष्क्रामं तालं तालं शम्य तालं सन्निपातम्। एतदेव द्विगुणितं विज्ञेयं तु चतुष्कलं लघ्वक्षरे द्वितीये तु दुर्भावेन्द्या कला स्मृता त्रिश्रतालसमुद्भूतं पादे षड्भिर्विभूषितं चतुश्शाखाख्यमित्येतत् गदितं चापरान्तकं यथा शाखा तथैवास्य प्रतिशाखा विधीयते। पश्चिमार्थसमासात्तु तथैवान्यपदा स्मृता शिरश्चैककलेनास्य कर्तव्यं पञ्चपाणिना वृत्तौ निवृत्तयोगश्च
गते वस्तु चतुष्टये शाखायां प्रतिशाखायां विशेषः पश्चिमे त्वयं षट्कलापातसंयुक्ते तालिके तु ततः स्मृते तथैककलयुक्तेन्दे विधिवत् पञ्चपाणिना यथाक्षरेणैव भवेदनयोरुपवर्तनम् उपोहनं च वस्त्वर्थं द्विकलं प्रत्युपोहनं दक्षिणे तु तथा वृत्तौ चतुष्कलमपीष्यते उल्लोप्यकं तु द्विगुरु द्विलक्ष्वन्दे गुरुस्मृतं शम्यातालौ द्विरभ्यस्तौ सन्निपातोऽन्त्य एव च प्रत्यक्षरकृतैः पातैः पञ्चभिः समलङ्कृतं चतुरश्रं समं छेदं वस्तु ज्ञेयं यथाक्षरं पूर्वोक्तेन विधानेन द्विचतुष्कलमिष्यते तस्य चाङ्गत्रयीते वैहायसिकमिष्यते तदेकाङ्गवरं ज्ञेयं द्वादशाङ्गवरं तथा प्रमाणं द्वादशकलं सप्तापातमथापिच्छ अस्य तु त्रिकलाशम्या तालस्त्रिकल एव च द्विकला च पुनः शम्या तालश्चैककलस्मृतः ततः शम्या ततस्तालः सन्निपातस्ततः परं शाखेयं प्रतिशाखा तु नित्यं मन्यपदा स्मृता यदा त्वस्य भवेदन्तस्तदान्ताहरणं बुधैः यथाक्षरेण नियमासंहार्यं पञ्चपाणिना स्वतालेनान्तहीनस्य संहारः परिकीर्तितः त्रिप्रकारनिवृत्तस्तु त्र्यङ्गोऽन्तस्त्रिविधः स्मृतः त्रिस्रश्च चतुरस्रश्च मिश्रश्च परिकीर्तितः स्थितप्रवृत्तेतस्याङ्गे महाजनिगमेव च स्यात् पञ्चपाणितालेन तदन्ताहरणं यदा तदा स्थितं भवेद्युग्मं तस्य पादविधिस्त्वयं शम्यापि द्विकलाकार्या तालोऽपि द्विकलस्मृतः चतुष्कलः सन्निपातः प्रवृत्तं मत इष्यते अस्य तु द्विकला शम्या तथा चैककला पुनः चञ्चत्पुटस्तु तालादिः सन्निपातस्ततः परं स्थिततालेन कर्तव्यं महाजनिगमस्य तु निवृत्ततालः कर्तव्यः प्रवृत्तस्यापि तत्त्वतः अत्र तालविधिश्चेष्टः प्रायशस्तु प्रवर्तने आदावुद्घट्टकः कार्यः परिवर्तक एव च युग्मे हि मिश्रतालत्वात् युग्मो ह्यन्तः प्रयुज्यते विविधैककसंयुक्तः सर्वश्चान्तविधिस्मृतः यथावदन्ततालोऽयं युग्मो मिश्रश्च कीर्तितः अधः परं प्रवक्ष्यामि त्रिस्रत्तालविधिं प्रति शम्या तु द्विकला पूर्वं ततस्तालो विधीयते त्रिकलः सन्निपातश्च प्रवृत्तं वाप्यतः परं प्रवृत्तम् अस्य कर्तव्यं यथावत् परिवर्तनं यथाक्षरप्रयुक्तेन नियमात् पञ्चपाणिना अत्रापि स्थिततालेन महाजनिगमिष्यते प्रवृत्ततालः कर्तव्यस्तथात्रापि निवृत्तिमान् युग्मौ च मिश्रतालत्वात् मिश्रोऽप्यन्तः प्रयुज्यते विविधैककसंयुक्तः सर्वश्चान्तविधिस्मृतः द्व्यङ्गमेकाङ्गमपि वा स्थितं कार्यं समासतः तत्र युग्मं भवेद्व्यङ्गं त्रिश्रमकाङ्गमेव च प्रवृत्तमपि विज्ञेयं द्व्यङ्गम् एकाङ्गमेव च माहाजनिगमेकाङ्गं त्र्यङ्गं संहरणं स्मृतं स्थितादिगः प्रवृत्तान्त एवमन्दविधिर्बुधैः उल्लोप्यके समायोज्य ऊहापोहविशारदैः प्रकरीवस्तु षण्मात्रं
पादाश्चैकोनविंशतिः वस्तु प्रमाणं कर्तव्यं तथैव च चतुष्कलं न यथाक्षरयोगेन न चापि द्विकलं स्मृतम् आद्यमात्राद्वयस्यान्तः शम्यातालान्वितो भवेत् मात्रात्रयस्य चान्तस्य शम्यैकैकान्ततः स्मृता चतुर्थ्यां द्वादशस्तालः पञ्चम्यां चाष्टमो मतः षष्ट्यां तु द्विकला शम्या तालश्च द्विकलो भवेत् पुनश्च द्विकलस्तालः शम्या च द्विकला पुनः शम्यातालश्च तालश्च शम्यातालस्तथैव च शम्यातालः सन्निपात इति वस्तु प्रकीर्तितम् यदा त्वर्थचतुर्थानि वस्तूनि प्रकरीभवेत् पश्चिमार्थपदस्यैव तदर्थं प्राङ्निवेशयेत् कनिष्ठासारितेनास्याः कार्यं संहरणं ततः पादः पूर्वः समः कार्यस्त्वपरान्तकशाखया ओवेन के द्वितीयः स्यात् तस्यैव प्रतिशाखया अनित्यः शीर्षके तालो माशखादस्ततः परम् षट्पातो द्वादशकल त्वस्य पादविधिस्त्वयं कर्तव्या द्विकला शम्या तालो द्विकल एव च पुनश्च द्विकलस्तालः शम्या च द्विकला पुनः पुनश्चैककलस्तालः सन्निपातः कलात्रये प्रायेण माक्षघातश्च विविधाङ्गः प्रकीर्तितः सन्निपातस्य पश्चार्थे कदाचिदुपवर्तनम् अस्य स्यात् कलिकेनैव तद्योज्यं पञ्चपाणिना सन्धिर्यथाक्षरेणैव कर्तव्यः पञ्चपाणिना एककं विवधो वापि तस्याङ्गं समुदाहृतम् अन्तस्य चतुरस्रस्य प्रवृत्ते यो विधिस्मृतः विविधाङ्गेन तेनैव चतुरस्रगमिष्यते सन्धिश्च वज्रतालश्च द्विधा साम्पिष्टकं मतम् सप्ताङ्गे द्वादशकलं द्वादशाङ्गे दशैव तु निष्क्राममादितः कृत्वा शम्यास्तिस्रः प्रयोजयेत् तालत्रयं ततश्चैव शम्यातालौ ततः परं शम्यातालौ ततः कार्यौ सन्निपातोऽन्त्य एव च ओवेन केतु सप्ताङ्गे सम्पिष्टकमिदं मतं द्विशम्यातालयोगेन द्वादशाङ्गे विचेष्यते पादानवैकादश वा सम्पिष्टकमुदाहृतं वज्रवत् सम्प्रयुक्तव्यम् उपवर्तनमेव च युक्ता विवधवृत्ताभ्यां प्रवेणी द्विविधा स्मृता पञ्चपाणिस्तु कर्तव्या प्रवीण्याश्च यथाक्षरः द्विकलो वापि मिश्रो वा प्रयोगोऽङ्गवशानुगः अन्देवास्याः प्रकर्तव्यं कदाचिदुपवर्तनं पञ्चपाणिविधानेन यथोक्तेनैव तद्भवेत् द्वितीयपादताळेन ह्युपपादश्च कीर्त्यते वज्रताळेन कर्तव्यम् अन्दाहरणमस्य तु जोविन्तकैतु षण्मात्रा पादाश्चैकोनविंशतिः अथाथीन्ति च मात्राणां
पञ्चानां पाद उच्यते तालशम्या च तालश्च शम्या तालस्तथैव च पञ्चानामपि मात्राणां विधिरेष यथाक्रमम् चतुर्दशोऽपि पञ्चम्यां मात्रायां ताल उच्यते चतुष्कलान्त्यया तुल्या षष्टिमद्रकमात्रया इति पादस्तथा चाष्टौ कलाह्याद्याह्युपोहनं ततश्चैव प्रयोक्तव्यं द्विकलं प्रत्युपोहनं पादाश्च सन्निपाताश्च विवधैककयोजिताः वर्णानुकर्षोष्टकलस्त्वन्यः प्रस्वार उच्यते तुल्यवर्णोपवहनो द्वितीयः पाद इष्यते शरीरतालः कर्तव्यः प्रस्वारोऽस्य विशेषतः द्विकलेनैव कर्तव्यो विशेषात् पञ्चपाणिना कला द्वादश निर्दिष्टं प्रमाणं चास्य तत्त्वतः रोविन्दकशरीरं तु षट्कलोपोहनं स्मृतं विवधो वा विवृत्तं वा तस्यादौ परिकीर्त्यते आकारवृत्तमस्य स्यात् चतुष्कं त्रिकमेव वा तस्योपरि यथेष्टं स्यात् अथस्ताङ्गयोजनम् अविशेषनिवृत्तं तु शीर्षकं सम्प्रयोजयेत् यथाक्षरेण तच्चैव कर्तव्यं पञ्चपाणिना आकारैककमस्यान्ते प्रवृत्तं नियमात् भवेत् इति रोविन्दकं प्रोक्तं स्यादुत्तरमतः परं मुखप्रतिमुखे स्यादम् उल्लोप्यकवदुत्तरे शाखा षडङ्गावरा स्यात् द्वादशाङ्गा परा स्मृता षट्पादा द्वादशकला शाखाज्ञेया प्रमाणतः तस्यां तु द्विकलस्तालः शम्या चैककला भवेत् तथा च द्विकलस्तालः शम्या च द्विकला ततः पुनश्च द्विकलस्तालः सन्निपातः कलात्रये शाखावत् प्रतिशाखा तु भवेदन्यपदात्तु सा अविशेषनिवृत्तिश्चाप्यस्यान्तो नियतो भवेत् अन्ते चास्य विशेषेण मध्ये चैव तु शीर्षकं तालोऽयं दक्षिणे मार्गे सप्तरूपस्य कीर्तितः य एवं दीक्षिते तालो वृत्तावपि स कीर्त्यते कलार्थं तु कला तत्र विशेषोऽन्यश्च कीर्त्यते अर्थयोगस्तु तत्कालात् अर्थकालः प्रकीर्तितः उल्लोप्य गोत्तरमुखे हित्वा युग्मैककं तथा चतुष्कलं स्याद्विकलं त्रिकलं च यथाक्षरं रोविन्दगोल्लोप्यकयोर्मद्रकोत्तरयोस्तथा शरीरेषु विधर्शेष शेषेषु प्रकृतिर्भवेत् प्रकृतावपि नेयं स्याद्विकलेन चतुष्कलं कालेनैव भवेद्वृत्ता अर्थयोगश्चतुष्कले वृत्तौ चतुष्कलो योगो दक्षिणे स्यात् कदाचन न मुखोपवहनेषु तु यो दक्षिणे तालविधिर्वृत्तौ च समुदाहृतः चित्रे व्यस्ते समस्ते वा तावुभौ परिकीर्तितौ शाखानिवृत्तादन्यत्र चित्रं तु भयमार्गिकम् इति मार्गत्रयोऽप्येतत् सप्तरूपं प्रकीर्तितम् द्विविधा प्रकृतिश्चास्य कुलगं भेद्यगं तथा एकार्थं कुलगं तत्र पृथक् भेद्यगमिष्यते नित्युक्तं पदनित्युक्तम् अनित्युक्तं तथैव च त्रिविधं चापि विज्ञेयं सप्तरूपं प्रयोक्तृभिः
बहिर्गीताङ्गशाखाभिर्युक्तं निर्युक्तमिष्यते बहिर्गीताङ्गहीनं चाप्यनिर्युक्तम् इति स्मृतम् बहिर्गीतविहीनं तु पदनिर्युक्तमिष्यते इत्येतत् सप्तरूपस्य प्रकृतं त्रिविधं स्मृतम् इति भारतीये नाट्यशास्त्रे तालवाद्यविधिः नाम 31तम अध्यायस्य चतुर्थभागः समाप्तः। धन्यवादः।